ప్రధానమంత్రి నరేంద్ర మోదీ గుజరాత్ లో రెండో రోజు పర్యటనలో భాగంగా సోమనాథ్ స్వాభిమాన్ సర్వ్ వేడుకల్లో పాల్గొన్నారు. సోమనాథ్ ఉత్సవాల్లో భాగంగా జరుగుతున్న శౌర్య యాత్రలో ఆయన పాల్గొని ఆలయ రక్షణ కోసం ప్రాణాలర్పించిన వీరులకు నివాళులర్పించారు. శతాబ్దాలుగా కాపాడుకుంటున్న యోధుల సంస్మరణగా ఈ శౌర్య యాత్ర నిర్వహిస్తారు. ధైర్యం, త్యాగం, శౌర్యానికి ప్రతీకలుగా 108 అశ్వాలతో కూడిన భారీ ఊరేగింపు నిర్వహించారు. ఈ వేడుకలను తిలకించేందుకు భక్తులు పెద్ద ఎత్తున తరలివచ్చారు. సోమనాథ్ ఆలయంపై 1026లో గజనీ మహమ్మద్ దాడి చేసి విధ్వంసం చేశాడు. పలువురు విదేశీ नमो वर्मिणे च परुथिने च नमः श्रुताय च श्रुतसेना च नमो दुन्दुभ्याय च हनन्याय च भगवते सांब सदाशिवाय महारुद्राय संगाः कर्णाजामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः ओम सुजातो ज्योतिका सहस्रम परूथमा सदस्वाहा ओ अग्ने विश्वरूप गो संयस्व विभावसो ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यः सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च सुपरं यज्ञोपवीतं फलमस्तु तेजः અંજાતમગ્રતઃ દેવા એ વખત જલ અર્પણ કરવાનું છે. મધ્યે પાનીયમ પૂર્વાપોષાનમ પુનઃ ભોજયેત. ઓમ પ્રાણાય સ્વાહા ઓમ અપાનાય સ્વાહા ઓમ અગ્નિર્દેવતા વાતો દેવતા સૂર્યો દેવા વિશ્વે દેવા દેવતા बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सेवन्तिका बकुलचम्पकपाटलाब्जैर् पुन्नागजातिकरवीररसारपुष्पैर् ॐ सप्तास्यासन् परिदयत्री सप्तसमिदः कृताः सोमेश्वराय संगाय सप्रियराय नमः. शंकर महारुद्र सोमेश्वराय संगाय सप्रियराय नमः. प्रार्थना पूर्वक नमस्कारान् समर्पयामि. બે વખત જલ અર્પણ કરવાનું છે. મધ્યે પાનીયમ પૂર્વાપોષાનમ પુનઃ ભોજયેત. ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम अग्निर्देवता वातो देवता सूर्यो देवा विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सेवन्तिका बकुलचम्पकपाटलाब्जैर् पुन्नागजातिकरवीररसारपुष्पैर् ॐ सप्तास्यासन् परिदयत्री सप्तसमिदः कृताः सोमेश्वराय संगाय सप्रियराय नमः. शंकर महारुद्र सोमेश्वराय संगाय सप्रियराय नमः. प्रार्थना पूर्वक नमस्कारान् समर्पयामि. બે વખત જલ અર્પણ કરવાનું છે. મધ્યે પાનીયમ પૂર્વાપોષાનમ પુનઃ ભોજયેત. ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम अग्निर्देवता वातो देवता सूर्यो देवा विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सेवन्तिका बकुलचम्पकपाटलाब्जैर् पुन्नागजातिकरवीररसारपुष्पैर् ॐ सप्तास्यासन् परिदयत्री सप्तसमिदः कृताः सोमेश्वराय संगाय सप्रियराय नमः. शंकर महारुद्र सोमेश्वराय संगाय सप्रियराय नमः. प्रार्थना पूर्वक नमस्कारान् समर्पयामि. બે વખત જલ અર્પણ કરવાનું છે. મધ્યે પાનીયમ પૂર્વાપોષાનમ પુનઃ ભોજયેત. ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम अग्निर्देवता वातो देवा
तपो यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं विष्णवे नमः विष्णवे नमः हरि हरि विष्णवे नमः ॐ नमः पार्वती पतये हर हर महादेव हर श्री सोमनाथ महादेव की